ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य तत्र 53 पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। अस्मिन् पाठे वयं पद्दन्नोमासन् रजसन् योषन् दोषन्य किञ्चकन्नुदन्नासञ्छस्प्रवृतिषु इति सूत्रम् आदाय या विचारसरणिः अस्माभिः अद्यत्वे क्रियमाणा वर्तते तं सूत्रं सम्बन्धत्वेन एव केचन विचाराः तत्र अस्माभिः विचारिताः। तत्रापि विशिष्य तत्र रसाभ्यां नोणः समानपदे इत्यस्मिन् सूत्रे तत्र इत्यनेन सूत्रेण तत्र यूषन् इत्यत्र षकारात् परतः विद्यमानस्य नकारस्य अणत्वचर्चा या अस्माभिः कृता, तस्मिन् यः अकारः सः अकारः स्थानिवद्भावं समवाप्य तत्र आदेशे अध्यारोपम् अर्हति। अर्थात् आदेशः स्थानिवद्भावः तत्र भवति, अर्थात् लोपादेशः अवत् भवति इति कृत्वा अकारेण व्यवधानं भवति। अकारेण व्यवधाने सति तर्हि रसाभ्यां नोणः समानपदे इत्यनेन सूत्रेण तत्र अणत्वं कर्तुं न शक्यते इति चेत् तर्हि तत्र उच्यते यत् अत्र यदि रसाभ्याम् इत्यनेन यदि णत्वं न भवति तर्हि प्रकृते वयं अट्कुप्वाङ्नुम् इत्यनेन एव णत्वम् अपि अत्र कर्तुं शक्नुमः। ततश्च तत्र अग्रे वयं पूर्वोत्तरासिद्धेन स्थानिवत् इति वार्तिकं पठितवन्तः। अर्थात् असिद्धकाण्डे आदेशः स्थानिवद् न भवति इत्युच्यते, परन्तु तस्य वार्तिकस्यापि अपवादवार्तिकम् अथवा बाधकं वार्तिकम् अस्माभिः तत्र पठितं। तस्य दोषः संयोगादिलोपलत्वणत्वेषु इति, यत् तत्र तस्य दोषः न बाधः, दोषः तत्र बाधः इति उच्यते। पूर्वोत्तरसिद्धेन स्थानिवत् इति यः निषेधः उच्यते स्थानिवद्भावस्य असिद्धकाण्डे, सः निषेधः संयोगादिलोपे कर्तव्ये, लत्वविधौ कर्तव्ये, णत्वविधौ च कर्तव्ये न प्रवर्तते इति पठितम्। अतः प्रकृते तत्र णत्वविधौ कर्तव्ये अपि तत्र पूर्वोत्तरासिद्धे न स्थानिवत् इति निषेधः न प्रवर्तते। अर्थात् अचः पूर्वविधौ इत्यनेन स्थानिवद्भावः भवत्येव, स्थानिवद्भावः भवत्येव इति कृत्वा तत्र स्थानी यः वर्तते सः तद्वत् लोपादेशः भवति। अतः अकारः पुनः व्यवधानभूतः मध्ये लभ्यते एव इति कृत्वा तर्हि अट्कुपाङ्नुं व्यवायेपि इत्यनेन एव सूत्रेण तत्र णत्वम् उच्यते। अपि च संयोगादिलोपे स्थानिवद्भावः त्रिपाद्यामपि भवति इत्यस्य चक्र्यत्र इति रूपम् अस्माभिः पठितं। तत्र स्थानिवद्भावाभावे ककारलोपः स्यात् इति च अस्माभिः ज्ञातं। लत्वविधौ निगाल्यते इति पठितं। तत्र अचिविभाषा इत्यनेन लत्वम् अत एव भवति यतः स्थानिवद्भावः भवति। एवञ्च माष वपनी इत्यत्र प्रातिपदिकान्तनुं विभक्तिषु च इत्यनेन णत्वं न भवति स्थानिवद्भावकारणात् इति इमानि अपि उदाहरणानि तत्र अस्माभिः क्रमशः दृष्टानि। एतावान् विशेषः अस्माभिः गते पाठे तत्र पठितः। नैव ततोपि अन्यस्यापि सूत्रस्य तत्र आरम्भः कृतः। न लोपः प्रातिपदिकान्तस्य इति सूत्रस्य सामान्यतया पदपरिचयः अस्माभिः प्राप्तः।
तन्नाम अत्र न इति वस्तुतः षष्ठ्यन्तं, तत्र षष्ठ्याः लुक् आर्षत्वात् मन्यते। लोपः इति प्रथमान्तं, प्रातिपदिका इत्यपि एकं षष्ठ्यन्तं पदं, तत्रापि षष्ठ्याः लुग् भवति, अन्तस्य इति तु षष्ठ्यन्तं भवति इति। तत्र अन्तस्य इति नकारस्य विशेषणं भवति इत्यपि अस्माभिः तत्र ज्ञातं। समीचीनम्। एतावान् विषयः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायां नाम एवं व्याख्यायाः पङ्क्तयः इत्थम् आसन्। कथं न इति स्थानषष्ठ्यन्तं पृथक्पदम् आर्षष्ठ्याः लुक् नकारस्य लोपः स्यादित्यर्थः, अन्तस्येति नकारस्य विशेषणम् अतएव नस्य विशेषणसापेक्षत्वात् इतः तु अग्रे पठनीयं वर्तते। अन्तस्येति नकारस्य विशेषणम् एतावत्पर्यन्तं पठितम् इति आसीत् 53 पाठः अजन्तपुल्लिङ्गप्रकरणस्य। अधुना 54 पाठः अथवा 54तमः पाठः अजन्तपुल्लिङ्गप्रकरणस्य अस्य तत्र अग्रे भवति आरब्धः। समीचीनम्। तत्र न लोपः प्रातिपदिकान्तस्य इत्यस्य सूत्रस्य एव विचारः अस्माभिः आदौ अत्र कर्तव्यः वर्तते। तस्य सूत्रार्थः द्रष्टव्यः वर्तते, परन्तु सूत्रार्थकरणात् प्राक् ये विषयाः अत्र सन्ति उच्यमानाः तेषां विषये अस्माभिः श्रोतव्यं वर्तते। तत्र कथयति नेति मूलं एतत् व्याख्यायां पश्यन्तु। अत एव च नस्य विशेषणसापेक्षत्वात् नाम नकारस्य विशेषणसापेक्षत्वात् लोपशब्देन समासः न भवति असामर्थ्यात्। नाम लोपशब्दः यः वर्तते तस्य नाम न इत्यस्य लोप इत्यनेन सह समासः न भवति। पृथक् पृथक् पदद्वयम् इदं भवति। यतः तत्र नः इति यत् षष्ठ्यन्तं वर्तते तस्य षष्ठ्यन्तस्य अन्वयः सम्बन्धः अन्तस्य इत्यनेन सह अपेक्षितः वर्तते। यद्यपि इदमपि सत्यं यद् लोपः कस्य कर्तव्यः इति चेत् लोपस्तु तत्र नकारस्य एव कर्तव्यः वर्तते। अस्य नकारस्य एव लोपः कर्तव्यः वर्तते। एतेन नाम नस्य इति लोपः इत्यत्रापि अन्वेति एवं खलु, परन्तु तस्य लोपः इत्यत्र एव अन्वयः नास्ति। तस्य लोपः इत्यत्र तु अभेदेन अन्वयः वर्तते, क्षन्तव्यः भेदेन अन्वयः वर्तते। यतः नस्य इत्यत्र षष्ठीविभक्तिः वर्तते, लोपः इत्यत्र तु प्रथमाविभक्तिः वर्तते। अभेदेन अन्वयः यत्र वर्तते येन सह वर्तते तत्पदं तु अन्तस्य इति भवति। नाम प्रातिपदिकस्य अन्ते भवेत् एषः नकारः, नाम अन्तः अयमेव नकारः, नाम अन्तिमः अयमेव नकारः भवतु। अतः अभेदेन अन्वयः अन्तस्य इति पदेन सह नः इत्यस्य अस्ति इति कृत्वा तत्र लोपः इत्यत्र समासार्थं सामर्थ्यं न भवति। तच्च कथं न भवति इति तदेव सामान्येन अत्र कारणमुक्तमेव। विशेषेण तु तत्र तन्नाम समर्थः पदविधिः इति सूत्रपठनवेलायाम् अस्माभिः ज्ञास्यते। नाम सामर्थ्यं यत्र भवति तत्रैव समासः भवति, असामर्थ्ये सति तु समासः न भवति इति। सम्यक्। अग्रे उच्यते कस्यान्तः इत्यपेक्षायां पदस्य इति अधिकृतं पदस्य इति अधिकारः अपि अत्र अनुवर्तते। समीचीनं। कथयति पदस्य इति अधिकृतम् अवयवषष्ठ्यन्तम् अन्वेति। पदस्य इति अधिकृतं
पदस्य इति अवयवषष्ठ्यन्तं वर्तते। पदस्य अन्तिमः यः नकारः तस्य इति अर्थः अत्र लब्धः भवति। सम्यक् अग्रे कथयति, पदस्य योऽयम् अन्तावयवः, एवं खलु, नाम पदस्य अन्ते यः वर्तते तस्य पदस्य एव अवयवभूतः, तस्य नकारस्य लोपः इति, तस्य नकारस्य लोपः भवति इति तत्र अर्थः सूत्रस्य ज्ञातः भवति, एवं खलु। परन्तु इत्येतावतापि सूत्रस्य अर्थः सम्पन्नतां न गतः वर्तते। तत्र उच्यते अग्रे, कीदृशं पदम् इत्यपेक्षायां, नाम तत् पदं कीदृशमपेक्षितं वर्तते, पदानि अपि बहुविधानि वर्तन्ते, एवं खलु। कीदृशं पदम् इत्यपेक्षायां प्रातिपदिक इति लुप्तषष्ठ्यन्तम् अन्वेति इति। प्रातिपदिक अन्तस्य इति, प्रातिपदिक इत्यत्र षष्ठ्याः लोपः खलु जातः वर्तते, अतः तत्र वस्तुतः तत्र प्रातिपदिकस्य इति पदं वर्तते, षष्ठ्याः लुकः वशात् तत्र श्रवणं न जायते। तर्हि कीदृशस्य पदस्य, यत् पदं प्रातिपदिकं भवेत्, एवं खलु। तर्हि इदानीं भवतां जिज्ञासा इतोपि वृद्धा स्यात्, किं भोः, पदमपि कदाचित् प्रातिपदिकं भवितुमर्हति वा? प्रातिपदिकं तु भिन्नं भवति, पदं भिन्नं भवति। प्रातिपदिकं यदा प्रातिपदिकात् यदा सुब् विधीयते तदा तदा तत् सुबन्तस्य, सुब्सहितस्य तदन्तस्य अर्थात् सुबन्तस्य प्रातिपदिक सुबन्तस्य पदसंज्ञा भवति इत्युच्यते। एकं प्रातिपदिकं पदं कथं वा भवितुमर्हति, एवं खलु। इति चेत् भवितुमर्हति, भवन्तः जानन्ति अपि, भवद्भिः तत् पठितमपि अस्ति, क्व स्वादिष्व सर्वनामस्थाने, एवं खलु। यूषन् इत्यतः शस् इति यदा परतः भवति, अथवा दत्तशस् इत्यत्र अस्माभिः पठितं खलु, तत्र प्रातिपदिकसंज्ञा आदौ प्राप्ता भवति, ततः भसंज्ञया तस्य बाधः क्रियते, एवं खलु। आम्, यत्र तु भसंज्ञया बाधः दृश्यते तत्र तु पदसंज्ञा न तिष्ठति तस्य प्रातिपदिकस्य, परन्तु यत्र भसंज्ञया बाधः भवितुं नार्हति अथवा प्रसङ्गः एव नास्ति, भसंज्ञायाः तत्र अवकाशः एव नास्ति, तत्र तु प्रातिपदिकसंज्ञा तत्र तु पदसंज्ञा तस्य भवत्येव, तस्य प्रातिपदिकस्य, यस्मात् परतः असर्वनामस्थानः यजादिस्वादि प्रत्ययः परतः भवति। समीचीनम्। आं, ततः किम् उक्तवान्, कीदृशं पदम् इत्यपेक्षायां प्रातिपदिक इति लुप्तषष्ठ्यन्तम् अन्वेति इति पठितम्। अग्रे गच्छामः। प्रातिपदिकसंज्ञं यत् पदं तत् योऽयम् अन्तावयवः तस्य, क्षन्तव्यः, तत् इति न, तस्य, किं पुनः पश्यन्तु, प्रातिपदिकसंज्ञं यत् पदं, नाम यत् पदं प्रातिपदिकसंज्ञम् अस्ति, तस्य योऽयम् अन्तावयवः नकारः, एवं खलु, तस्य अन्तावयवः यः अयं नकारः वर्तते तस्य लोपः स्यात् इति, तस्य लोपः भवति इति तत्र अर्थः। समीचीनम्। अग्रे उच्यते, अतएव प्रातिपदिकान्तस्य इति न समस्तम् एकपदम् इति। प्रातिपदिकान्तस्य इति समस्तम् एकमेव पदं नास्ति, अत्र समासः अस्ति इति न शङ्कनीयम्, एवं खलु। यतः अस्माभिः सूत्रार्थः अत्र ज्ञातः अपि च अपेक्षितः अपि एवमेव। प्रातिपदिकसंज्ञं यत् पदं, नाम तादृशं पदं यस्य प्रातिपदिकसंज्ञा अपि भवति, यस्य प्रातिपदिकत्वम् अपि भवति, तस्य योऽयम् अन्तावयवः नकारः, नाम तादृशस्य पदसंज्ञाभूतस्य प्रातिपदिकस्य अन्तावयवः यः नकारः, तस्य अथवा एवमपि वक्तुं शक्यते, तस्य प्रातिपदिकसंज्ञकस्य पदस्य अन्तावयवः यः नकारः, तस्य लोपः स्यात् इति अर्थः अस्माकम् अपेक्षितः, अवगतश्च अत्र वर्तते, एवं खलु। ततः कथयति, नाम इदं तु उक्तमेव, नाम अत्र प्रातिपदिकं तत्र नाम प्रातिपदिक
अन्तस्य इत्यनयोः समासः नास्ति, पृथक् पृथक् इदं पदद्वयम् अत्र सन्धिवशात् दीर्घाः श्रूयते इत्येतावानेव अत्र विशेषः, तावदेव। अग्रे उच्यते तस्य पदशब्देन अन्वितत्वेन, एवं खलु, कस्य प्रातिपदिक इत्यस्य, एवं खलु, तदेव उक्तं खलु, न तत् समस्तपदं नास्ति, अपि तु पृथक् प्रातिपदिकमिति प्रातिपदिकस्य इति पृथक् पृथक् पदं वर्तते, अन्तस्य इति च पृथक् पदं वर्तते। तत्र कथयन्नस्ति तस्य पदशब्देन अन्वितत्वेन अन्तशब्देन असामर्थ्यात् इति। एवं खलु, नाम तस्य कस्य प्रातिपदिक इत्यस्य पदशब्देन अन्वितत्वेन, पदस्य यदि यः अधिकारवशात् लभ्यते तेन सह अन्वयः वर्तते अस्य कस्य प्रातिपदिकस्य इत्यस्य। अन्वितत्वेन, अन्वयो नाम सम्बन्धः, अन्वितत्वेन अन्तशब्देन असामर्थ्यात्, अन्तशब्देन तत्र सामर्थ्यं नास्ति इति। तस्य अन्वयः अन्यत्र वर्तते, पदस्य इति यदनुवर्तते खलु, तेन सह अस्य अन्वयः सम्बन्धः वर्तते, अन्तशब्देन सह अस्य सम्बन्धः नास्ति, अतः सामर्थ्यमेव अत्र नास्ति। प्रातिपदिक अन्त इत्यनयोः मध्ये प्रकृते सामर्थ्यमेव नास्ति, भिन्नभिन्नस्थले अन्वयसम्भवात् अथवा अन्वयकारणात्, अन्वयो नाम सम्बन्धः, सम्बन्धकारणात् प्रकृते सामर्थ्यमेव नास्ति, एवं खलु। अतः प्रकृते तत्र प्रातिपदिक इत्यस्य अन्त इत्यनेन सह समासः अस्ति इति न भ्रमणीयं, सम्यक्, तत्र इदं कारणम् उच्यते। तदाह नेति प्रातिपदिकयेति च लुप्तषष्ठिके पदे इति मूले पश्यन्तु। नेति अर्थात् न इति, प्रातिपदिक इति च, सूत्रे प्रातिपदिक इति च यद्वर्तते लुप्तषष्ठीके पदे, नाम अनयोः द्वयोः अपि विभक्तेः श्रवणं न भवति। अत्र या विभक्तिः वर्तते तयोः द्वयोरपि विभक्त्योः अत्र लोपः अस्ति इति, समीचीनम्। ततः अग्रे उच्यते तदन्तस्येति, मूले पश्यन्तु, प्रातिपदिकसंज्ञकं यत्पदं तदन्तस्य नकारस्य लोपः स्यात्, नाम तादृशं पदमपेक्षितम् अस्माकं यस्य प्रातिपदिकसंज्ञा अपि स्यात्, तस्य अन्ते यः नकारः तस्य लोपः भवति इति अर्थः, समीचीनम्। कथयति तस्य पदस्य अन्तावयवः यः नकारः तस्य इत्यर्थः, नाम प्रातिपदिकसंज्ञापन्नस्य अथवा प्रातिपदिक संज्ञाभूतस्य पदस्य यः अन्त्यः नकारः, अन्तावयवः यः नकारः तस्य तत्र लोपः भवति। लोपश्च नाम अदर्शनम् इति भवति इत्यपि भवन्तः जानन्त्येव, समीचीनम् इत्युच्यते। ततः अत्र निमित्तं विशेषेण किमपि नोक्तम् इत्यपि अवधानं कुर्वन्तु, एवं खलु, नाम तत् प्रातिपदिकं पदसंज्ञं स्यात्, पदसंज्ञं नाम तदेव, ततः परतः तदेव स्वादिः प्रत्ययः कश्चन स्यात्, असर्वनामस्थानः, तदैव स्वादिष्वसर्वनामस्थाने इत्यनेन तस्य पदसंज्ञा भविष्यति। तच्च वयम् अग्रिमेषु उदाहरणेषु अपि पश्यन्तः स्मः, द्रक्ष्यामश्च, एवं खलु। तर्हि तत्र तादृशस्य एव अन्तावयवस्य नकारस्य लोपः भवति इत्युक्तम्। अग्रे पश्यन्तु, प्रातिपदिकग्रहणं किम् इति कथयति। न लोपः अन्तस्य,
न लोपोऽन्तस्य इत्येव खलु वक्तुं शक्यते स्म। प्रातिपदिक इत्यस्य ग्रहणं कुतः क्रियेत? तद् यद्यपि मूलेन पृष्टम् इदम् अथवा अयं विषयः मूलेन उक्तः, मूलेन पृच्छ्यते, परन्तु तत्र विचारः क्रियमाणः वर्तते। नाम प्रातिपदिकग्रहणं सूत्रे कुतः कृतम् इति, अतः तत्र कथयति अहन् इति तिङन्तस्य न भवति इति, एवं खलु। तत्र प्रातिपदिकग्रहणं यदि न क्रियेत तर्हि प्रातिपदिकं यद् नास्ति, प्रातिपदिकभिन्नं किम् अहन् इति क्रियापदं वर्तते, एवं खलु। हन् धातोः बहुवचने पूर्वमपि इदं क्रियापदम् अस्माभिः विचारितम्, एवं खलु। हन् धातोः तत्र लङि बहुवचनम्, एवं किल, लङि वा लुङि वा। अहन् कथयति अहन् इति तिङन्तस्य न भवति, नाम तिङन्तस्य पदस्य अत्र लोपः, नाम नकारः यः वर्तते तस्य नकारस्य लोपः न भवति। कुतः? यतः अहन् इति प्रातिपदिकं नास्ति। अतः अहन् इत्यादीनां क्रियापदानामपि विद्यमानस्य नकारस्य लोपः यथा न स्यात्, एवं खलु। तदर्थं तत्र प्रातिपदिकम् इत्युच्यते इति। अहन् इति पदं स्यात् नाम तदङ्गीक्रियते, यतः तस्य तिङन्तत्वं वर्तते, वा न वा? तस्य तिङन्तत्वं वर्तते इति कृत्वा तस्य पदत्वं स्यात्। पदत्वमस्ति परन्तु प्रातिपदिकत्वं नास्ति, प्रातिपदिकसंज्ञा तस्य न वर्तते। अतः यदि तत्र नाम प्रातिपदिकग्रहणं यदि न क्रियेत सूत्रे, तर्हि प्रातिपदिकभिन्नं यत् क्रियापदं वर्तते अथवा तिङन्तं वर्तते तत्र विद्यमानस्य नकारस्यापि लोपः स्यात् इति भावः। सम्यक्। इति तु प्रातिपदिकग्रहणं कुतः कृतम् इत्यस्मिन् विषये उक्तम्। अधुना तावत् पदग्रहणं कुतः क्रियते इत्यस्मिन् विषये अग्रे उच्यमानं वर्तते। कथयति पदग्रहणं किम्? पदग्रहणं कुतः क्रियते अस्मिन् सूत्रे, वा न वा? न लोपः प्रातिपदिकान्तस्य। पदग्रहणं कुतः आगतं? सूत्रे साक्षात् न पठितं वर्तते इत्यत्रापि अस्माभिः किञ्चित् अवधानं कर्तव्यं वर्तते। पदम् इति सूत्रे साक्षात् न पठितं वर्तते, परन्तु अनुवृत्त्या अस्माभिः गृहीतम्, अनुवृत्त्या स्वीकृतम्, एवं खलु। तत्र उक्तं खलु प्रातिपदिकसंज्ञं यत् पदं तदन्तस्य, तर्हि पदमेव अत्र अपेक्षितम्, अपदं तु नापेक्षितम् इति। अतः तदेव पृच्छति पदग्रहणं किं राजानौ इति। नाम पदग्रहणं कुतः क्रियते? एवं खलु। तर्हि तत्र यदि पदग्रहणं न स्यात् इति, तर्हि राजानौ इत्यत्र राजन् इति शब्दस्य यः नकारः श्रूयमाणः वर्तते तस्यापि लोपः स्यात्, एवं खलु। तर्हि राजन् इति शब्दात् कः प्रत्ययः? औ इति प्रत्ययः वर्तते। समीचीनम्। औ इति प्रत्ययस्तु तत्र तदेव प्रथमाविभक्तेः द्विवचने भवति। राजानौ, राजन् औ राजानौ, अथवा द्वितीयाविभक्तेः द्विवचने अपि भवति। प्रथमाविभक्तेः द्विवचने अस्य नाम औ इत्येव, द्वितीयाविभक्तेः द्विवचने औट् इति कथयन्ति, एवं खलु। तर्हि तत्र पदग्रहणं यदि न क्रियेत तर्हि केवलं यत् प्रातिपदिकं वर्तते परन्तु पदं तु नास्ति तस्यापि नकारस्य लोपः स्यात्। यतः तत्र
राजानौ इति प्रयोगः वर्तते। राजन् इति शब्दस्य प्रथमविभक्ते द्विवचने इति चिन्तयन्तु। औ इति वर्तते प्रत्ययः, तर्हि राजन् औ, एवं खलु। तर्हि तत्र एषः नकारः यः अस्ति सः नकारः न लोपः प्रातिपदिकान्तस्य इत्यनेन सूत्रेण लोपं प्राप्तुं नैव शक्नोति इत्युच्यते। कुतः एतेन लोपः भवितुं नार्हति? यतोहि राजन् औ इत्यवस्थायां राजन् इति अस्ति खलु, तस्य प्रातिपदिकसंज्ञा अस्ति, अङ्गीकुर्मः, परन्तु पदसंज्ञा नास्ति इत्यपि तत्र स्मर्तव्यम्। पदसंज्ञा तु तदैव भवति स्म यदि स्वादिष्वसर्वनामस्थाने इत्यस्य सूत्रस्य प्रवृत्तिः अत्र भवति स्म। स्वादिष्वसर्वनामस्थाने इत्यस्य सूत्रस्य प्रवृत्तिरेव नास्ति इति कृत्वा तत्र अस्य प्रातिपदिकस्य राजन् इति प्रातिपदिकस्य पदसंज्ञा अपि नास्ति। कुतः? स्वादिप्रत्ययः परतः नास्ति, पदसंज्ञा नास्ति, केवला प्रातिपदिकसंज्ञा अस्ति, केवला प्रातिपदिकसंज्ञा अस्ति इति कृत्वा न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः अत्र नैव क्रियते। एवं खलु। राजन् इत्यत्र विद्यमानः नकारः तथैव तिष्ठति, राजानौ इति रूपं सिद्धं भवति। समीचीनम् इति कश्चन विषयः। नाम दलप्रयोजनानि अत्र उक्तानि, नाम इदमिदं पदम् अत्र अपेक्षितं, तस्मिन् सति एव इष्टता सर्वत्र भवति इति भावः। सम्यक्। अग्रे कथयति, ननु न लोपे सति यूषभ्याम् इत्यत्र सुपि च इति दीर्घः स्यात् इत्युच्यते। विचारः क्व प्रवर्तते अस्माकं? तृतीयाविभक्तेः द्विवचने, एवं किल। तत्र तृतीयाविभक्तेः तत्र मूलतः शब्दः भवति यूष इति, तस्य स्थाने यूषन् इति आदेशः खलु क्रियते, एवं किल। स च अयम् आदेशः तस्यैव तृतीयाविभक्तेः द्विवचनस्य अयं प्रसङ्गः, यूषन् भ्याम्। कथयति तत्र नकारस्य लोपः भवति, न लोपः प्रातिपदिकान्तस्य इत्यनेन, तत्रैव कथयन् अस्ति, ननु न लोपे सति यूषभ्याम् इत्यत्र सुपि च इति दीर्घः स्यात् इति, एवं खलु। यथा रामभ्यां रामाभ्यां तद्वत् अत्रापि यूषाभ्याम् इति सुपि च इत्यनेन दीर्घः स्यात् वा न वा। ततः अग्रे कथयति, यूषभिः इत्यत्र यूषभिः इत्यत्र अतोभिस ऐस् इत्यत्र ऐसादेशः स्यात् इति। यूषभिः इत्यत्र तदेव नकारस्य लोपानन्तरं तृतीयाविभक्तेः बहुवचनम् ऐसादेशः स्यात्, अतोभिस ऐस् इति, वा न वा। कथयति, यूषभ्यः इत्यत्र बहुवचनं झल्येते इति एत्वं स्यादित्यत आह। बहुवचने झल्येत्, तेन सूत्रेण प्रकृते एत्वं स्यात्। बहुवचने परतः यूष इत्यत्र षकारोत्तरवर्तीयः अकारः, तस्य एत्वं भवतु, एवं खलु। अतः यूषेभ्यः इति वक्तव्यम्, एवं खलु। तृतीयविभक्तेः द्विवचने बहुवचने, तृतीयविभक्तेः बहुवचने, तत्र बहुवचने झल्येते न एत्वमपि स्यात् इति शङ्क्यते। सम्यक्। तेषां सम्प्राप्तिः जाता वर्तते। इदानीम् एतेषां कथं सम्प्राप्तिः भवति? तदर्थं तु तत्र तन्नाम अत्र यः प्रसङ्गः चर्च्यमानः वर्तते तदनुगुणं तत्र बाध्यबाधकभावः अपि बुद्धौ स्थापनीयः भवति। सम्यक्। कथयति, न लोपस्य असिद्धत्वादिति इत्यादि इति मूले पश्यन्तु। न लोपस्य असिद्धत्वात् दीर्घः ऐस्त्वं
दीर्घः ऐस्त्वम् एत्वञ्चन इत्युच्यते। अत्र नलोपः यः वर्तते तस्य असिद्धत्वं वर्तते। क्व तत्र तत्र युषभ्यां युषभिः इत्यत्र दिषु तदेव कथयति। पुनः पश्यन्तु। युषभ्येत्यत्र बहुदिनं जल्यते इति एतं स्यादित्यदाह नलोपस्य असिद्धत्वादिति इत्यादि पूर्वम् उक्तं खलु मूले पश्यन्तु। नलोपस्य असिद्धत्वात् दीर्घः ऐस्त्वम् ऐत्वञ्चन नाम नलोपस्य तत्र असिद्धत्वा नाम नलोपः सिद्धः एव नास्ति। नलोपः सिद्धः एव नास्ति तर्हि बहुवचने तत्र भ्यामि परतः नकारेण व्यवधाने सति तत्र खलु षकारोत्तरवर्ती यः अकारः वर्तते तस्य स्थाने दीर्घः न भवति। सम्यक्। यथा नलोपः असिद्धः वर्तते। नलोपः प्रातिपदिकान्तस्य एषा तत्र त्रिपादी वर्तते खलु इति कृत्वा अतः यूषेभ्यः यूषभ्यः यूषाभिः इत्यादीनि रूपाणि अथवा यूषैः इत्यादीनि रूपाणि तत्र न भवन्ति। तेषु अत्र जागरूकैर्भाव्यं। नलोपः प्रथमान् नलोपः एवं नलोपः प्रातिपदिकान्तस्य इत्यनेन यः नलोपः कृतः सः सिद्धः अस्ति नास्ति वा इत्यपि तत्र चर्चनीयम् इति भावः। समीचीनम्। अग्रे किं कथयति इति पश्यामः। इत्यादीति अर्थात् इत्यादिशब्देन तत्र अन्येषामपि यूषन्नादेशपक्षीयाणां रूपाणां सिद्धिः अवगन्तव्या इति भावः। समीचीनं। तर्हि आम्, तृतीया द्विवचने यूषभ्याम् इति यूषन्नादेशपक्षे रूपं, यूषाभ्याम् इति यूषन्नादेशाभावपक्षे रूपम्, अर्थात् यूषिति अकारान्तस्य रूपं। बहुवचने यूषभिः तदेव नलोपः प्रातिपदिकान्तस्य इत्यनेन तत्र नकारस्य लोपः भविष्यति। सम्यक्। अपि च आम्, तत्रापि तद्वदेव नलोपस्य असिद्धत्वं भवति। अतः एव तत्र भिसः स्थाने ऐसादेशः न भवति। यूषभिः इत्येव तत्र श्रूयते। तदुक्तमेव खलु पूर्वम्। अत एव सः पक्षः आरब्धः खलु। यूषभ्याम् इत्यत्र सुविचति दीर्घः स्यात्, यूषभिः इत्यत्र असोभिः सैः स इत्यनेन ऐसादेशः स्यात्। परन्तु तदिदम् उभयमपि न भवति नलोपस्य असिद्धत्वात्। यतोहि नलोपः त्रिपाद्यां खलु भवति इति कारणात्। अतः अत्रापि ऐसादेशः न भवति। इदानीं चतुर्थीं विभक्तिं प्रति आगच्छामः। तत्र यूषन्नादेशपक्षे अल्लोपोनः नाम ङे प्रत्यये परतः अल्लोपोनः इत्यनेन अकारस्य लोपे सति यूषं यूष् न ए यूष्णे ततः रषाभ्याम् इति वा अट्कुपुमाङ्मम् इति वा णत्वे सति यूष्णे इति रूपं भवति। पक्षे यूषाय रामशब्दवत् रूपं भवति, रामाय इतिवत्। द्विवचने अत्रापि यूषभ्यां तदेव नलोपस्य असिद्धत्वात् तत्र नकारव्यवधानेन सुपि च इत्यनेन दीर्घः न भवति। समीचीनम्। बहुवचने यूषभ्यः एवं खलु। अपि च पक्षे यूषाभ्यां यूषेभ्यः इति रूपद्वयमपि तत्र भवति। तृतीया बहुवचने च यूषैः इति तत् प्रायः मया न उक्तं, भवद्भिः तत्र अपि अवधानं कर्तव्यम्। समीचीनम्।
चतुर्थी विभक्तिः सम्पन्ना। पञ्चमीं विभक्तिं प्रति आगच्छामः। तत्र कथयति पश्यन्तु व्याख्याता अग्रे। यूष्णे इति एकं प्रयोगम् उक्तवान् खलु, अपरं प्रयोगं कथयति यूष्णः इति। तर्हि तत्र तदेव यूषन् नाम यूषशब्दस्य स्थाने यूषन्नादेशः ङसि परतः, ङस् इत्यस्य अस् इति अवशिष्यते इति वयं जानीमः। अल्लोपो नः इत्यनेन सूत्रेण षकारोत्तरवर्ती यः अकारः तस्य लोपः भवति, लोपः क्रियते। अतः यूष्ण अस्, यूष्णस्। ततः प्रकृते सुप्रत्ययः यः वर्तते, नैव, अस् इत्यस्य सकारस्य ऋत्वं विसर्गः च भवति, णत्वं च भवति, यूष्णः इति रूपं सिद्धं भवति पञ्चमी विभक्तेः एकवचने। ततः तत्र द्विवचने यूषभ्यां पूर्ववद् भवति, अपि च पञ्चमी विभक्तेः एकवचने यूषात् इति यूषन्नादेशाभावपक्षे रूपं। समीचीनं। द्विवचने यूषभ्यां यूषाभ्यां, बहुवचने यूषभ्यः यूषेभ्यः इति रूपद्वयं यथा चतुर्थ्यां साधितं तद्वद् अत्रापि भविष्यति, रूपद्वयं रूपद्वयम्। इदानीं षष्ठ्याः क्रमः। षष्ठीविभक्तेः एकवचने यथा ङसि परतः रूपं तद्वदेव अत्रापि यूषन्नादेशपक्षे। तत्र ङसि परतः यूषणः इति साधितं तद्वदेव अत्रापि यूष्णः इति प्रयोगः सिद्धः भवति। समीचीनं। ततश्च तत्र नाम यूषन्नादेशाभावपक्षे यूषस्य। समीचीनं। द्विवचनस्य रूपं दत्तमस्ति व्याख्यात्रा, तत् पश्यन्तु। यूष्णोः, अत्र ओस् प्रत्ययः परतः भवति, अतः यूष इति शब्दस्य स्थाने यूषन्नादेशः, अल्लोपो नः अकारलोपः, यूष्ण ओस्, यूष्णोस्, णत्वं यूष्णोस्, सस्य रुत्ते विसर्गे सति यूष्णोः इति रूपं भवति। पक्षे यूषयोः इति रूपमपि भवति रामशब्दवत्। सम्यक्। बहुवचने कथयति व्याख्याता यूष्णाम् इति आदिशब्दार्थः, अर्थात् आदिशब्देन एतानि सर्वाणि अपि रूपाणि अवगन्तव्यानि इति। यूषन्, एवं यूषशब्दस्य यूषन्नादेशः आमि परतः, यूषन् आम्, अलोपः यूषन् आम्, यूष्णाम्, तदनन्तरं णत्वं यूष्णाम् इति रूपं भवति। यूषन्नादेशाभावपक्षे तु यूषाणाम् इति रूपं तत्र अवगन्तव्यं। समीचीनं। ततः सप्तमी विभक्तेः एकवचने तत्र कश्चन विशेषः वर्तते। सः विशेषः अधुना अस्माभिः द्रष्टव्यः वर्तते। अतः तत्र कथयति पश्यन्तु किम्। यूषन् ङि इति स्थिते, ङि प्रत्ययः भवति यूषशब्दस्य स्थाने, यूषन्नादेशपक्षे एषा चर्चा अधुना क्रियमाणा वर्तते। यूषन् ङि इति स्थिते अल्लोपो नः इति नित्ये अल्लोपे प्राप्ते, एवं खलु, अल्लोपो नः इत्यनेन नित्यतया अल्लोपः प्राप्यमाणः अस्ति। प्राप्ते सूत्रम् अत्र आरभ्यते विकल्पार्थं, नाम अल्लोपः विकल्पेन भवतु तदर्थम् अग्रे अत्र सूत्रम् आरभ्यते। समीचीनं। तच्च सूत्रं भवति एवम्। विभाषाङिष्योः इति। तत्र प्रथमं पदं भवति विभाषा, तच्च प्रथमान्तं भवति। ङिष्योः, अस्य विग्रहः भवति एवं। ङिश्च शीश्च, ङिष्यौ, तयोः, ङिष्योः इति, एवं खलु। अत्र इतरेतरयोगद्वन्द्वसमासः भवति। ङिश्च शीश्च, ङिष्यौ तयोः, ङिष्योः इति।
विभाषा इति प्रथमान्तम् इत्युक्तमेव। ङस्योः इत्यत्र सप्तमी विभक्तिः वर्तते। सप्तमी विभक्तेः द्विवचनान्तम् इदं पदं भवति। अल्लोपोनः इति समग्रमपि सूत्रम् अनुवर्तते। अङ्गस्य भस्य इत्यनयोः च अधिकारः वर्तते। व्याख्याता अपि कथयन्नस्ति अल्लोपोनः इत्यनुवर्तते अङ्गस्य इति भस्य इति च अधिकृतम्। एवं खलु। ततः अग्रे कथयति भस्य इत्यनेन च असर्वनामस्थानयजादिस्वादिपरत्वं पूर्ववत् अनः लभ्यते इति। नाम भस्य इति अधिकारः यः अत्र आयाति, भसंज्ञकः नाम स एव कः असर्वनामस्थानयजादिस्वादिपर अजादिस्वादिपरः यः वर्तते, अथवा असर्वनामस्थानयजादिस्वादिपरत्वं यस्य वर्तते तस्य एव भत्वम् इति च यचिभम् इति सूत्रपठनवेलायाम् अस्माभिः साधु ज्ञातम्। सम्यक्। अग्रे उच्यते भस्य इत्यनेन च असर्वनामस्थान अस्तु तज्जातं। नाम किमुक्तं पुनः वदामि असर्वनामस्थानयजादिस्वादिपरत्वं पूर्ववत् अनः लभ्यते। नाम अनः अन्वयः कथं पङ्क्तेः अनः भस्य इत्यनेन नाम यूषन् इत्यत्र यः अन् वर्तते तस्य पूर्ववत् असर्वनामस्थानयजादिस्वादिपरत्वं लभ्यते। नाम एतादृशः अर्थः अत्र भस्य इति अधिकाराश्रयणेन लभ्यते, यश्च अर्थः अल्लोपोनः इत्यत्रापि अस्माभिः लब्धः इति भावः। समीचीनम्। अग्रे कथयति तदाह अङ्गावयव इति। पश्यन्तु तत्र मूले पश्यन्तु अङ्गावयवः नाम सूत्रार्थं पश्यन्तु अङ्गावयवः असर्वनामस्थानयजादिस्वादिपरः यः अन् तस्याकारस्य लोपः वा स्यात् ङिष्योः परयोः इति। किमपि नास्ति अल्लोपोनः इत्यस्य यः सूत्रार्थः वर्तते खलु तत्र वा स्यात् नाम ङिष्योः वा लोपः स्यात्, ङिष्योः परतः वा लोपः स्यात् इत्येतावदेव योजनीयं, तावदेव, नान्यत् किमपि। अन्यः सर्वोऽपि सूत्रार्थः यथा पूर्वं पठितः तद्वत् एव अत्रापि वर्तते, भेदो नास्ति। केवलः अयमेव भेदः ङिप्रत्यये परतः शी इति च परतः शी इति च यदा परतः भवति तदा तत्र अन् इत्यस्य विकल्पेन अन् इत्यस्य अकारस्य विकल्पेन लोपः भवति इति। समीचीनम्। अग्रे कथयति ङिष्योरिति। मूले पश्यन्तु ङिष्योः परयोः अर्थात् सूत्रार्थे उक्तम् इति अर्थः। कथयति ङिश्च शी च इति विग्रहः, स च विग्रहः अस्माभिः कृतः। सम्यक्। इतः अग्रे व्याख्याता किं कथयन्नस्ति तद्वयं पश्चात् पश्यामः। आदौ उदाहरणयोः सिद्धिं कृत्वा गच्छामः। एवं खलु। मूले यूषणि यूषणि, पुनः वदामि पठन्तु तत्र पश्यन्तु च यूषणि यूषणि इति उदाहरणद्वयं दत्तं वर्तते। तर्हि तत्र विभाषा ङिष्योः इत्यनेन सूत्रेण षकारोत्तरवर्ती यः अकारः तस्य अकारस्य लोपपक्षे यूषणि इति रूपं भवति। सम्यक्। ततश्च लोपाभावपक्षे यूषणि इति रूपं भवति, तावदेव। यूषन् इ अलोपः यूष् न इ यूष्णि अणत्वं यूष्णि, यत्र अस्य लोपः न भवति तत्र यूषणि इति रूपं तथैव अत्र भवति इति भावः। अतः सप्तमी विभक्तेः एकवचने तत्र त्रीणि रूपाणि विकल्पेन अकार लोपे सति रूपद्वयं यूष्णि यूषणि
अपि च यूषन्नादेशाभावपक्षे यूषे रामशब्दवत् रूपं भविष्यति। एवं खलु। इति तु विभाषाज्ञस्योः इत्यस्य उदाहरणद्वयम्। अग्रे च अस्य सूत्रस्य अपेक्षा भविष्यति, वयम् अग्रेपि पठिष्यामः एतत् सूत्रम्। तत्र व्याख्यात्रा किमपि उच्यमानं वर्तते, तत् पश्यामः। नपुंसकाच्च इति विहितः एव अत्र शीगृह्यते। एवं खलु। नाम प्रकृते नपुंसकाच्च इत्यनेन सूत्रेण, नाम नपुंसकात् परतः विद्यमानयोः जश्रसोः शी भवति इति तेन उच्यते। केन? नपुंसकाच्च इत्यनेन सूत्रेण। एवं खलु। इत्येव अर्थः खलु अस्य। तद् अस्माभिः अजन्तनपुंसकलिङ्गप्रकरणे सूत्रमिदं पठिष्यते। तत्र क्लीबात् परस्य औङः शी स्यात्। नैव जश्रसोः न भवति, औङः शी स्यात्। अर्थात् औ इति द्विवचने यः वर्तते तस्य, अपि च द्वितीयाद्विवचने, प्रथमाद्विवचने द्वितीयाद्विवचने च यः प्रत्ययः भवति तयोः स्थाने यः शी इति आदेशः भवति सः अत्र गृह्यते। एवं खलु। न तु जश्रसोः शिः इति। अपरमपि सूत्रं वर्तते खलु, जश्रसोः शिः इति। तेन तत्र जस् इत्यस्य स्थाने शस् इत्यस्य च स्थाने शी इति आदेशः विधीयते। सम्यक्। तस्य अर्थः कः? क्लीबात् अनयोः शिः स्यात्। नाम नपुंसकलिङ्गात् परतः यः जस् यः च शस्, तयोः द्वयोः स्थाने शि इति आदेशः भवति। शि इत्यस्य इ, ह्रस्वः इ इति अवशिष्यते। किञ्च तत्र शी इत्यस्य इ अवशिष्यते। समीचीनम्। तर्हि तत्र जश्रसोः शि इत्यनेन यः शि, नाम पूर्वपक्षी वदति, पूर्वपक्षी किं कथयति, जश्रसोः शि इत्यनेन शि इत्येव उच्यते वा न वा? तेनैव तत्र तेनापि अत्र विग्रहः कर्तुं शक्यते खलु। ङिश्च शिश्च, अथवा ङिश्च शिश्च, ङिषि तयोः, ङिष्योः, एवमपि विग्रहः युज्यते खलु। अत्र दीर्घः एव आश्रयणीयः, अथवा दीर्घः एव अत्र वर्तते इति कथम् उच्यते? नाम दीर्घः शी इति आदेशः यः वर्तते, यस्य इ अवशिष्यते। एवं खलु। सः एव अत्र वर्तते इति कथमुच्यते? वारिवारिणी वारीणि, वारिवारिणी वारीणि, द्विवचने अन्ते ई अवशिष्यते खलु। सः एतेन विहितः शी अस्ति, तस्य ई इति अवशिष्यते। केन? नपुंसकाच्च। तर्हि सः एव अत्र वर्तते, न तु जश्रसोः शि इत्यनेन सूत्रेण जश्रसोः स्थाने विहितः शि अत्र स्वीक्रियते। कुतः, कथमेदमुच्यते? तदेतदर्थमुच्यते, तस्मिन् परे भत्वा सम्भवात्। नाम शि प्रत्यये परतः भत्वं न लभ्यते। कुतः न लभ्यते इत्येतत् शि इत्यस्य सर्वनामस्थानसंज्ञा भवति, अतः न लभ्यते। केन उच्यते सर्वनामस्थानसंज्ञा इति चेत् सूत्रम् अस्ति, शि सर्वनामस्थानम् इति। भत्वाय परतः किमपेक्षितं भवति? असर्वनामस्थाने यजाज्वादिपरत्वम् अपेक्षितं भवति। अयं तु शि इत्यस्य तु शि सर्वनामस्थानम् इत्यनेन सर्वनामस्थानसंज्ञा उच्यते। अग्रे पठिष्यते सूत्रम्। एवं खलु। तर्हि तत्र उच्यते नपुंसकाच्च इत्यनेन यः शी विधीयते। एवं खलु।
औङः स्थाने औ इत्यस्य स्थाने औट् इत्यस्य च स्थाने, एवं खलु? तर्हि तस्य किं सर्वनामस्थानसंज्ञा नास्ति वा इति चेत् नास्ति। कुतः? सुट् अनपुंसकस्य, अनपुंसकस्य एव सुटः सर्वनामस्थानसंज्ञा भवति। अयं तु यस्य स्थाने शी आदेशः क्रियते, ययोः स्थाने तौ कौ ओ अपि च औ, क्षन्तव्य औ अर्थात् प्रथमाद्विवचनम्, अपि च औङ् अर्थात् द्वितीयाद्विवचनम्। एतौ तु नपुंसकात् विहितौ इति कृत्वा अनयोः सर्वनामस्थानसंज्ञा न भवति। अतः अनयोः स्थाने कृतः यः आदेशः शी, तस्यापि सर्वनामस्थानसंज्ञा न भवति, सः तु असर्वनामस्थानसंज्ञकः भवति। अतः असर्वनामस्थानयजास्वादिपरकत्वे सति अत्र पूर्वस्य भसंज्ञा लभ्यते, क्लेशो नास्ति। अतः नपुंसकाच्च इत्यनेन विहितः शी एव अत्र गृह्यते इति भावः। सम्यक्। तस्य च उदाहरणम् अत्र न दत्तं वर्तते। तस्य उदाहरणं तु वयम् अग्रे द्रक्ष्यामः। यतोहि अत्र विभाषा ङिष्योः इति यत् सूत्रं वर्तते किल, तस्य ङी परतः अथवा ङां परतः एव, ङी प्रत्यये परतः एव उदाहरणम् उक्तं वर्तते। शी परतः विकल्पेन अनः अनः अकारस्य लोपस्य उदाहरणं तु अस्माभिः अग्रे द्रक्ष्यते। तत्र प्रसिद्धम् उदाहरणं यथा इदं तत्र साम सामनि सामानि, तत्र द्विवचने साम्नि इत्यपि रूपं भवति। साम्नि सामनि, नैव एतत्तु ङीपरकत्वस्य एव उदाहरणं वर्तते। शीपरकत्वस्य उदाहरणं किम्? एवं खलु, तस्य उदाहरणं काशिकायामपि अधुना न दत्तं, परन्तु भवन्ति उदाहरणानि किल। प्रायः नामन् शब्दस्य विकल्पेन उदाहरणानि भवन्ति वा इति। नाम नामनि नामानि, तत्र नामनि इति द्विवचने विकल्पेन उदाहरणं भवति, नाम्नि इति भाति, एवं खलु। परन्तु तत्रापि नामनि इति दृश्यते। तर्हि औङि परतः विकल्पेन अनः अ इत्यस्य लोपस्य उदाहरणं मूले आगमिष्यति, परन्तु सद्यः अस्माभिः चिन्तयितुं शक्यते। तत्र शीपरकत्वस्य उदाहरणम्, आम्, तत्र सङ्गतम् उदाहरणं स्मृतं मया। अहन् शब्दः, अहन् अहनि अह्नि अहानि, तत्र द्विवचने, प्रथमाद्विवचने द्वितीयाद्विवचने च रूपद्वयम्, अहनि अह्नि, एवं खलु। द्वितीयाद्विवचने अहनि अह्नि इति, तच्च अस्माभिः सा व्यवस्था च अस्माभिः अग्रे पठिष्यते। अहन् शब्दनिरूपणावसरे हलन्तनपुंसकलिङ्गेषु पठिष्यते। सद्यः तु अत्र ङि प्रत्ययपरतः, अर्थात् सप्तमी विभक्तेः एकवचनं ङि इति यः प्रत्ययः भवति, तस्मिन् परतः विकल्पेन अनः अ इत्यस्य लोपस्य विकल्पेन उदाहरणं दृष्टं। नाम विकल्पेन लोपस्य उदाहरणद्वयम् अत्र साधितं, यूषणि यूषणि इति। आम्, तर्हि शी अत्र नपुंसकाच्च इत्यनेन विहितः एव गृह्यते, न तु जश्रसोः शीः इत्यनेन शि इति यस्य ह्रस्वः इकारः अवशिष्टः भवति, सः तु न अत्र गृह्यते। अत्र शी इत्येव गृह्यते, तत्र यस्य दीर्घः इ इति अवशिष्टो भवति इत्यर्थः। सम्यक्। तदनन्तरम् अग्रे कथयति, पक्षे इति मूले पश्यन्तु, पक्षे रामवत्, यूषन्नादेशः भावपक्षे इत्यर्थः। तानि च रूपाणि अस्माभिः अनुपदमेव उक्तानि एव।
अतः तदेव पक्षे यूषेति रूपं भविष्यति। द्विवचने यूष्णोः इति यूषन्नादेशपक्षे रूपं, यूषयोः इति यूषन्नादेशाभावपक्षे रूपं। बहुवचने तत्र यूषसु इति रूपं भविष्यति, नकारस्य लोपः भविष्यति। ततः परतः यूषेषु अपि च नलोपः नकारस्य असिद्धत्वात् तत्र बहुवचने झल्येत् इत्यपि न भवति, यथा रामेषु इत्यत्र भवति। आम्, यूषन्नादेशः यस्मिन् पक्षे न भवति तत्र तु यूषेषु इत्येव रूपं भवति इति विशेषः। सम्यक्, समीचीनम्। इति यूषशब्दविषये अत्र कश्चन विशेषः उक्तः। इदानीम् अन्ये के शब्दाः अत्र अवशिष्टाः वर्तन्ते तत्रापि दृष्टिपातस्य अपेक्षा वर्तते। समीचीनं। तत्र पादशब्दविषये पठितं, दन्तशब्दविषये पठितं, नासिका तु स्त्रीलिङ्गे पठिष्यते, मासशब्दविषये पठितं, हृदयशब्दविषये तु नपुंसकलिङ्गप्रकरणे पठिष्यते, निशा असृज इति सर्वम् अग्रे पठिष्यते। यूषशब्दविषये पठितम् अस्माभिः। अग्रे दोष इति शब्दः वर्तते। अग्रे यकृत्, छकृत्, उदक्, आस्य एते सर्वेपि नपुंसकलिङ्गे वर्तन्ते, अतः नपुंसकलिङ्गप्रकरणे एतेषां विषये चर्चा भवेत्। दोषशब्दः वर्तते, तस्य स्थाने दोषन् इति आदेशः भवति। एवं खलु? दोष इति शब्दस्य स्थाने दोषन् इति आदेशः भवति। तद्विषये केचन विशेषाः अग्रे वक्ष्यन्ते अत्र। समीचीनं। परन्तु तत् कथयन् ग्रन्थकारः इदानीं तत्र कांश्चन सिद्धान्तान् अपि प्रतिपादयन् वर्तते। केषाञ्चन सिद्धान्तानां प्रतिपादनपूर्वकम् अधुना पद्दन्नो मास हृन्नृसंयोषन् इत्यादि सूत्रविषये अग्रे व्याख्याति, कथयति। व्याख्यातारं पश्यामः। अथ क्वचित् शसादिभ्यः अन्यत्रापि पदाद्यादेशं साधयितुमाह इति। क्वचित् शसादिभ्यः अन्यत्र अपि, शस्प्रभृतिषु इति खलु उक्तं। तर्हि पञ्चप्रत्ययास्तु तत्र नान्तर्भवन्ति के? सु औजस् अम् औट्। शसादिषु नाम शस्प्रभृतिषु नाम शसादयः ये प्रत्ययाः वर्तन्ते तेषु परतः पादादीनां पदादयः आदेशाः भवन्ति पद्दन्नो मास इत्यनेन इति एतावता अस्माभिः पठितं वर्तते, ज्ञातं वर्तते, सूत्रार्थस्य अवगतः वर्तते। समीचीनं। परन्तु किं कथयति पश्यन्तु। अथ क्वचित् नाम क्वचित् प्रयोगं दृष्ट्वा, प्रयोगानुरोधेन शसादिभ्यः अन्यत्रापि, शसादिभ्यः अन्ये के वर्तन्ते? पञ्च, सु औजस् अम् औट् इति, अथवा अन्योपि कश्चन प्रत्ययः भवितुमर्हति, तद्रक्ष्यामः। कथयति अन्यत्रापि पदाद्यादेशं साधयितुमाह, नाम पदादयः एते आदेशाः अन्यत्र, नाम शसादिभ्यः अन्यत्रापि, नाम शसादयः ये वर्तन्ते तेभ्यः अन्ये ये प्रत्ययाः वर्तन्ते तेषु प्रत्ययेषु परतः अपि एते पदादयः आदेशाः भवन्ति, तत्रापि युक्तिः वर्तते इति साधयितुमाह। युक्तिः अपि तत् अतः एव यतोहि तादृशाः प्रयोगाः दृश्यन्ते तत्र। समीचीनं। कथयति पद्दन्नो इति सूत्र इति प्रकारे इति मूले पश्यन्तु। पद्दन्नो इति सूत्रे नाम पद्दन्नो मास हृन्नृसन् यूषन् दोषन् यकिञ्चकन्नुदन्ना सञ्चस् प्रभृतिषु इति सूत्रे प्रभृतिग्रहणं प्रकारार्थं प्रकारार्थं वर्तते। कथयति प्रकारे इति, प्रकारः नाम सादृश्यम्, एवं खलु? नाम प्रभृतिग्रहणम् प्रभृतिशब्दः आरम्भार्थे अपि खलु प्रयुज्यते।
आद्यर्थे अपि उपयुज्यते, परन्तु सादृश्यार्थे अपि भवति, अथवा प्रकारार्थे अपि प्रभृतिशब्दः भवति। आरम्भार्थे एव न भवति, प्रकारार्थे अपि भवति। प्रकारः नाम सादृश्यम् इति अस्ति उच्यमानं। समीचीनं। तच्च प्रत्ययत्वेन बोध्यम् इति। तच्च प्रत्ययत्वेन बोध्यम् इत्यतः वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठे तावत् अयमेव विशेषः अत्रैव उपसंह्रियते। शसादिभ्यः अन्ये ये प्रत्ययाः वर्तन्ते तेषु परतः अपि केचन प्रयोगाः तादृशाः सन्ति यत्र पदादयः आदेशाः एते दृश्यन्ते, ये सूत्रेण उक्ताः वर्तन्ते, ताश्च युक्तीः वयम् अग्रिमे पाठे द्रक्ष्यामः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र चतुष्पञ्चाशः पाठः अथवा चतुष्पञ्चाशत्तमः पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।